ओम श्री गुरुभ्यो नमः। हरि ओम। अथ अथर्ववेदस्य वृषरोगनाशनसूक्तम्। ओम यद्येकवृषोऽसि सृजारसोऽसि यदीतिवृषोऽसि सृजारसोऽसि यदीतिवृषोऽसि सृजारसोऽसि यदि चतुर्वृषोऽसि सृजारसोऽसि यदि पंचवृषोऽसि सृजारसोऽसि यदि षड्वृषोऽसि सृजारसोऽसि यदि सप्तवृषोऽसि सृजारसोऽसि यद्यष्टवृषोऽसि सृजारसोऽसि यदि नववृषोऽसि सृजारसोऽसि यदि दशवृषोऽसि सृजारसोऽसि यद्येकादशोऽसि सोपोदकोऽसि। अथ अथर्ववेदस्य ब्रह्मजाया सूक्तम्। ओम ते वदन् प्रथमा ब्रह्म किल्विषे कूपारसदिलोमा तरिष्वा बीडुर्हरास्तप उग्रम यो भूरापो देवी प्रथमजारुतस्य सोमो राजा प्रथमो ब्रह्मजायां पुनः प्रायच्छद्दहुरूणीयमानः अनवर्तिता वरुणो मित्र आसीदग्निर्होता हस्तगुष्यानीनाय हस्ते नैव ग्राह्य आधिरस्य ब्रह्मजायेति तोचोदवोचत् न दूताय प्रहेयाय यस्य एषा तथा राष्ट्रं गोपितं क्षत्रियस्य यमाहुस्तासारकैशाविकेशीदिदुच्छुना ग्राममपपद्यमानां सा ब्रह्मजाया विदुनोति राष्ट्रं यत्र प्रासादि ससौल्कसीनाम्। ब्रह्मचारी चारति वेवी सद्विशस्य देवाना भक्तत्येकमङ्गम् तेन जाया मन्वाविन्दन् बृहस्पतिः सोमेन नीतां जुह्वा अन्नदेवा देवाया एतस्या मदन्तपूर्वे सप्त ऋषयस्तपसा ये निषेदुः भीमा जाया ब्राह्मणस्यापनीता दुर्धां दधामि परमेभ्यो मन् ये गर्भा अपपद्यन्ते जागृत्युच्चापलुप्यते वीराये तृष्यन्ते मिथो ब्रह्मजाया हीनस्थितान् उत यत्पतायो दशस्त्रिया पूर्वे अब्राह्मणाः ब्रह्मा चेध्वस्तमग्रहीत् स एव पतिरे कथा ब्राह्मण एव बधिर्मराजन्यो न वैश्याः तत्सूर्यप्रब्रुवन्नेति पञ्चभ्यो मानवेभ्यः पुनर्वै देवा अददुः पुनर्मनुष्या अददुः राजान सत्यं गृह्णाना ब्रह्मजाया पुनर्ददुः पुनर्दाय ब्रह्मजायां कृत्वा देवीर्निकिल्बिषम् ऊर्जं पृथिव्या भक्त्योरुगायमुपासते नास्य जाया सतबाहि कल्याणी तल्पमासये यस्मिन् राष्ट्रे निरुध्यते ब्रह्मजाया चित्या नवीकरणपृथुषीरास्तस्मिन् वेश्म निजायते
यस्मिन् राष्ट्रे निरुध्यते ब्रह्मजाया चित्या नास्य क्षत्ता निष्कृग्रीवस्सुनानात्यग्रतः यस्मिन् राष्ट्रे निरुध्यते ब्रह्मजाया चित्या नास्य श्वेतः कृष्णकर्णो धुरीयुक्तो माहीयते यस्मिन् राष्ट्रे निरुध्यते ब्रह्मजाया चित्या नास्य क्षेत्रे पुष्करिणी नाण्डिकं जायते विषम् यस्मिन् राष्ट्रे निरुध्यते ब्रह्मजाया चित्या नास्मै वृष्णिं विदहन्ति ये स्यादोहमुपासते यस्मिन् राष्ट्रे निरुध्यते ब्रह्मजाया चित्या नास्य धेनुः कल्याणी नारडवान् सह हते धुरम् बीजानिर्यत्र ब्राह्मणी गात्रीं वसतिः पायया हरिः ओम्।